ॐ वराहवदनायै नमः ॐ वराह्यै नमः ॐ वररूपिण्यै नमः जगदम्बायै नमः ॐ तारुण्यै नमः ॐ नमः ॐ शङ्खिन्यै नमः ॐ चक्रण्यै नमः ॐ गड्गशूलगदाहस्ताय नमः िण्ये नमः ॐ हलसकादिसमायुक्ताय नमः ॐ भक्तानाम् अभयप्रधाय नमः ॐ इष्टार्धदायिन्ये नमः नमः ॐ नमः अन्धे अन्धिन्यै नमः ॐन्धे रुन्धिन्यै नमः ॐ जम्भे जिम्भिन्यै नमः शत्रुनाशिन्यै नमः ॐ अष्टभुजाय नमः चतुर्हस्तायै नमः ॐ मुन्मत्तभैरवाङ्गस्ताय नमः ॐ कपिललोचनायै नमः लोकेश्यै नमः ॐ नीलमणिप्रभायै नमः ॐ मञ्जनाद्रिक्प्रतीकाशाय नमः ॐ सिंहारूढायै नमः ॐ त्रिलोचनाये नमः श्यामलायै नमः ॐ परमायै नमः ॐ ईशान्यै नमः ॐ नील्यै नमः ॐ सन्निभाये नमः त्मिकायै नमः ॐ अम्बिकायै नमः ॐ जगधारिण्यै नमः ॐ भक्तो नमः ॐ सगुणाय नमः नि शङ्कर्ये नमः ॐ महारूपाय नमः ॐ महेश्वर्ये नमः ॐ महेन्द्रितायै नमः ॐ विश्वव्यापिन्ये नमः ॐ देव्ये नमः ॐ पशुना कृष्णाङ्गाय नमः ॐ परमेश्वरवल्लभाय नमः ॐ सुधाय नमः ॐ स्तु नमः ॐ सुरेशान्ये नमः ॐ ब्रह्मादिवरधा ण्ये नमः ॐ सुराणाम् अभयप्रधाय नमः ॐ वराहदेहसम्भुदाय नमः ॐ श्रोणीवारालसे नमः ॐ क्रोधिन्ये नमः शुभदायै नमः ॐ अशुभवारिण्ये नमः ॐ शत्रूणां वाक्स्तम्भनकारिण्ये नमः ॐ शत्रूणां गतिस्तम्भनकारिण्ये नमः ॐ शत्रूणां मदिस्तम्भनकारिण्ये नमः शत्रूणाम् अक्षिस्तम्भनकारिण्यै नमः ॐ शत्रूणां मुखस्तम्भिन्ये नमः ॐ शत्रूणां जिह्वास्तम्भिन्यै नमः ॐ शत्रूणां निग्रहकारिण्यै नमः ॐ शिष्टानुग्रहकारिण्यै नमः सर्वशत्रुक्षयं कये नमः ॐ सर्वशत्रुसाधनकारिण्ये नमः ॐ सर्वशत्रुविद्वेषणकारिण्ये सर्वशत्रु नमः ॐ भैरवीप्रियायै नमः ॐ मन्द्रात्मिकायै नमः यन्त्ररूपाय नमः ॐ तन्त्ररूपिण्ये नमः ॐ पीडात्मिकायै नमः ॐ देवदेव्ये नमः ॐ श्रेस्कारिण्ये नमः ॐ चिन्दिदार्थप्रधायिन्ये नमः ॐ भक्तालक्ष्मीविनाशिन्यै नमः ॐ सम्वत्प्रदायै नमः ॐ सौख्यकारिण्यै नमः ॐ बाहुवाराह्यै नमः ॐ स्वप्नवाराह्यै नमः ॐ भगवत्यै नमो नमः ॐ ये नमः ॐ सर्वाराध्याये नमः ॐ सर्वमयाये नमः ॐ सर्वलोकात्मिकाये नमः ॐ महिषासनाये नमः ॐ बृहद्वारायै नमः ാഹ്യഷ്ടോത്തരശതാമാവലി സമ്പൂർണ വീഡിയോ ഇഷ്ടമായെങ്കിൽ ലൈക്ക് ചെയ്യാനും ഇതുപോലുള്ള വീഡിയോകൾ ലഭിക്കാനായി ചാനൽ സബ്സ്ക്രൈബ് ചെയ്യാനും തൊട്ടടുത്തുള്ള ബെല്ലൈക്കൺ ക്ലിക്ക് ചെയ്യാനും മറക്കരുതേ ഇനി നമുക്ക് അടുത്ത വീഡിയോയിൽ കാണാം ഏവർക്കും ശുഭദിനം ആശംസിക്കുന്നു